मनोन्मनाय नमः शुद्धोदकेन स्नापयामि त्र्यंबकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् श्रीसाम्बाय नमः भस्मं धारयामि गन्धं द्वारां दुरादृष्टां नित्यपुष्पां करेषणे ईश्वरीगुं सर्वभूतानां तागिवोपत्रये श्रियां श्रीसाम्बाय नमः गन्धं धारयामि त्रिगलं त्रिगुणाकारं त्रिनेचन्द्र त्रियायुधं त्रिसंवारम् एकबिल्वं शिवार्पणं बिल्वपत्राणि धारयामि तुरेवणसम्भूतं नानागुणसमन्वितम् आनन्दसौरभं पुष्पं गृहीता विदुत्तमं श्रीसाम्बाय नमः पुष्पं धारयामि नैवेद्यं षट्सोपेतो नानाभक्षसमन्वितं दधिक्षेण द्रोपेतो नैवेद्यं प्रतिगृह्यतां श्रीसाम्बाय नमः नैवेद्यं नैवेद्ययामि पूज्यफलसमायुक्तं नागबल्लेधरयुक्तं कर्पूर्णचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां श्रीसाम्बाय नमः ताम्बूलं समर्पयामि आगमार्थं तु देवानां गमनार्थं